सर्वेभ्यः नमस्कारः. आदौ त्रिवारम् ओङ्कारम् उच्चैः वदामः. स्वागतं. प्रतिदिनं श्रूयतां मूलं कार्यक्रमे सर्वेषां स्वागतम्. ध्येयमन्त्रं पठामि. पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्. संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्. संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्. संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्. आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्. हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा, संरक्षणनु कुर्याम विश्वं शान्तिसमन्वितम्. सर्वेभ्यः श्रूयते वा? आं महोदय, श्रूयते. धन्यवादः, धन्यवादः. शुभोदय. शुभोदय. प्रतिदिनं वर्गविवराणि, प्रतिदिनं नववादतः सार्धनववादतः पर्यन्तम् ईटि समये, फ्री कान्फरेन्स् काल् समये माध्यमेन अमरकोशवर्गं प्रचलति. उपदशान् श्लोकान् शृणुमः. ध्वनिमुद्रणं त्रिवारं शृणुमः. म्यूट् मध्ये स्थित्वा अनुवदामः च. प्रतिश्लोके पदानि कानि सन्ति इति पश्यामः. आदौ नामलिङ्गानुशासनं नाम अमरकोशस्य मङ्गलाचरणं पाठयामि. पदानि यस्य ज्ञानदया सिन्धोरघादस्यानघा गुणाः, सेव्यताम् अक्षयो धीराः स श्रियै चामृताय च. इदानीं श्लोकं प्रति गच्छामः. तुषाल्मलीवेष्टे रोचनः कूटशाल्मलिः, चिरबिल्वो नक्तमालः करजश्च करञ्जके. पिच्छातुषाल्मलीवेष्टे रोचनः कूटशाल्मलिः, चिरबिल्वो नक्तमालः करजश्च करञ्जके. पिच्छापदम् अकारान्तस्त्रीलिङ्ग मूलशब्दः पिच्छा, अर्थः शाल्मली क्वाथः. शाल्मली वेष्टः अकारान्तः पुल्लिङ्ग शाल्मली वेष्ट इति मूलशब्दः, अर्थः शाल्मली क्वाथः. रोचनः अकारान्तः पुल्लिङ्ग रोचन मूलशब्द, कृष्णशाल्मली इति अर्थः. कूटशाल्मलिः इकारान्तः पुल्लिङ्ग कूटशाल्मली मूलशब्दः, कृष्णशाल्मली. चिरबिल्वः अकारान्तः पुल्लिङ्ग चिरबिल्व, करञ्जवृक्षः इति अर्थः. नक्तमालः अकारान्तः पुल्लिङ्ग नक्तमाला, करञ्जवृक्षः इति अर्थः. करजः अकारान्तः पुल्लिङ्ग करज मूलशब्द, करञ्जवृक्षः इति अर्थः. करञ्जकः अकारान्तः पुल्लिङ्ग करञ्जक मूलशब्द, करञ्जवृक्षः. एतानि शाल्मली वेस्ट् शाल्मली वृक्ष इत्यस्य काटन्
सम्बन्धः वृक्षः अस्ति. एतानि सर्वाणि वृक्षाणि आयुर्वेद औषधे उपयोगं कृतवान्. अग्रेसरामः प्रतीर्यः पूतिकरजः पूतिकः कलिमारकः करञ्जभेदाष्टग्रन्थः मर्कट्यङ्गारवल्लरी. प्रतीर्यः पूतिकरजः पूतिकः कलिमारकः करञ्जभेदाष्टग्रन्थः प्रकीर्यः अकारान्तः पुल्लिङ्ग प्रकीर्यमूलशब्द कण्टकवत् करञ्जकः कण्टकवत् करञ्जः अर्थः. पूतिकरजः अकारान्तः पुल्लिङ्ग पूतिकरजमूलशब्दः कण्टकवत् करञ्जः. पूतिकः अकारान्तः पुल्लिङ्ग पूतिकमूलशब्द कण्टकवत् करञ्जः इति अर्थः. कलिमारकः अकारान्तः पुल्लिङ्ग कलिमारक इति मूलशब्द कण्टकवत् करञ्जः इति अर्थः. षड्ग्रन्था अकारान्तः स्त्रीलिङ्ग षड्ग्रन्था मूलशब्दः करञ्जभेदः. मर्कटी इकारान्तः स्त्रीलिङ्ग मर्कटी इति मूलशब्द करञ्जभेदः अर्थः. अङ्गारवल्लरी इकारान्तः स्त्रीलिङ्ग अङ्गारवल्लरी करञ्जभेदः इति अर्थः. करञ्जवृक्षस्य अन्यजाति अत्र विवरणम् अस्ति. प्रतीर्यः पूतिकरजः पूतिकः कलिमारकः करञ्जभेदाष्टग्रन्थः मर्कट्यङ्गारवल्लरी. प्रतीर्यः पूतिकरजः पूतिकः कलिमारकः करञ्जभेदाष्टग्रन्थः मर्कट्यङ्गारवल्लरी. रोही रोहितकः प्लीह शब्दाडिमपुष्पकः गायत्री बालतनयः कदिरोदन्तभावनः. रोही रोहितकः प्लीह शब्दाडिमपुष्पकः गायत्री बालतनयः कदिरोदन्तभावनः. रोहिणः नकारान्तः पुल्लिङ्ग रोहिण् मूलशब्दः रोहितवृक्षः रोहितकवृक्षः. रोहितकः अकारान्तः पुल्लिङ्ग रोहितक रोहितकवृक्षः इति अर्थः. क्लीहशत्रुः उकारान्तः पुल्लिङ्ग क्लीहशत्रु मूलशब्दः रोहितकवृक्षः. दाडिमपुष्पकः अकारान्तः पुल्लिङ्ग दाडिमपुष्पक इति मूलशब्द रोहितकवृक्षः इति अर्थः. गायत्री इकारान्तः स्त्रीलिङ्ग गायत्री मूलशब्दः. कदिरः वृषस्य नाम कदिरः. बालतनयः अकारान्तः पुल्लिङ्ग बालतनय मूलशब्द कदिरः. कदिरः अकारान्तः पुल्लिङ्ग कदिर मूलशब्द कदिरः इति अर्थः. दन्तधावनः अकारान्तः पुल्लिङ्ग दन्तधावन मूलशब्द कदिरः. कदिरः एकम् आयुर्वेद औषधीयाम् अतीव उपयुक्तं वृक्षः अस्ति. तस्य त्वक् अतीव बलवान् अस्ति. तस्मात् कदिरः वृक्षः सर्वेषां भवति, परन्तु उत्तरप्रदेश अलीगढ़ डिस्ट्रिक्ट् अतीव
बहूनि वृक्षाणि सन्ति. एतत् वृक्षस्य काष्ठेन गृहाणि कृषिकस्य उपयुक्तानि वस्तूनि उत्पादयति, किन्तु जलसम्बन्धेन यः काष्ठः क्लेशः न भवति. पुनः श्लोकानि रोहि रोहितकः क्लीह शब्दाडिमपुष्पकः गायत्री बालतनयः कदिरो दन्तधावनः. रोहि रोहितकः क्लीह शब्दाडिमपुष्पकः गायत्री बालतनयः कदिरो दन्तधावनः. रोहितवृक्षः, रोहित इत्युक्ते रक्तवर्णः. वृक्षः रोहितवृक्षः रक्तवर्णः भवति. अरिमेदो विखदिरे कदरः खदिरे सिते सोमवल्कोऽप्यसंव्याघ्र पुच्छगन्धर्वहस्तकौ. अरिमेदो विखदिरे कदरः खदिरे सिते सोमवल्कोऽप्यसंव्याघ्र पुच्छगन्धर्वहस्तकौ. अरिमेदः अकारान्त पुल्लिङ्ग, अरिमेद मूलशब्द, दुर्गन्धिकदिरः अर्थः, विट्कदिरः अकारान्त पुल्लिङ्ग, विट्कदिर दुर्गन्धिकदिरः, कदरः अकारान्त पुल्लिङ्ग, कदर श्वेतकदिरः इत्यर्थः, सोमवल्कः अकारान्त पुल्लिङ्ग, सोमवल्क मूलशब्द, श्वेतकदिरः, व्याघ्रपुच्छः अकारान्तःपुल्लिङ्ग, व्याघ्रपुच्छ इति मूलशब्दः अर्थः, एरण्डः, गन्धर्वहस्तकः अकारान्तःपुल्लिङ्ग, गन्धर्वहस्तक अर्थः एरण्डः. एरण्डः अतीव उपयुक्त वृक्षः अस्ति. तैल अतीव आयुर्वेद अतीव उपयोगं भवति. कास्टर् आयिल्, कास्टर् सीड् प्लाण्ट् एरण्डः. अरिमेदो विखदिरे कदरः खदिरे सिते सोमवल्कोऽप्यसंव्याघ्र पुच्छगन्धर्वहस्तकौ. अरिमेदो विखदिरे कदरः खदिरे सिते सोमवल्कोऽप्यसंव्याघ्र पुच्छगन्धर्वहस्तकौ. एरण्ड उर्मूकश्च रुचकश्चित्रकश्च सः चञ्चुः पञ्चाङ्गुलो मण्डवर्धमानव्यडम्बकाः. एरण्ड उर्मूकश्च रुचकश्चित्रकश्च सः चञ्चुः पञ्चाङ्गुलो मण्डवर्धमानव्यडम्बकाः. एरण्डः अकारान्त पुल्लिङ्ग, एरण्ड शब्दः मूलशब्द, एरण्डः अर्थः. अत्र सर्वाणि पदानि एरण्डः इति अर्थः. उरुबूकः अकारान्त पुल्लिङ्ग, उरुबूक मूलशब्दः. रुचकः अकारान्त पुल्लिङ्ग, रुचक मूलशब्दः. चित्रकः अकारान्त पुल्लिङ्ग, चित्रक मूलशब्दः. चञ्चुः उकारान्तः पुल्लिङ्ग, चञ्चु इति मूलशब्दः. पञ्चाङ्गुलः अकारान्तः पुल्लिङ्ग, पञ्चाङ्गुल इति मूलशब्दः. मण्डः
అకారాంతః పుల్లింగ మండ మూల శబ్ద వర్ధమానః అకారాంతః పుల్లింగ వర్ధమాన మూల శబ్ద వ్యడంబకః అకారాంతః పుల్లింగ వ్యడంబక మూల శబ్ద ఇతాని అష్టః ఏరండః ఏరండః సూచితవాన్ కాస్టర్ ప్లాంట్ కాస్టర్ సీడ్ ప్లాంట్ ఏరండ ఉరుగుంకశ్చ రుచకశ్చిత్రకశ్చ సహా చంచుః పంచాంగులో మండ వర్ధమాన వ్యడంబకాః ఏరండ ఉరుగుంకశ్చ రుచకశ్చిత్రకశ్చ సహా చంచుః పంచాంగులో మండ వర్ధమాన వ్యడంబకాః అల్పా శమీ శమీర స్యాత్ శమీసత్తు ఫలాశివా పిండీతకో మరువకః శ్వసనః కరహాటకః అల్పా శమీ శమీర స్యాత్ శమీసత్తు ఫలాశివా పిండీతకో మరువకః శ్వసనః కరహాటకః శమీరః అకారాంతః పుల్లింగ శమీర మూల శబ్ద అల్ప శమీ అర్థ శమీ ఇకారాంతః స్త్రీలింగ శమీ మూల శబ్ద శమీ వృక్ష సక్తు ఫలా అకారాంతః స్త్రీలింగ సక్తు ఫలా శమీ వృక్ష ఇత్యర్థ శివ ఆకారాంతః స్త్రీలింగ శివ మూల శబ్ద శమీ వృక్ష పిండీతక అకారాంత పుల్లింగ పిండీతక మయనఫల వృక్ష మరూబక అకారాంత పుల్లింగ మరూబక మయనఫల వృక్ష శ్వసన అకారాంత పుల్లింగ శ్వసన మూల శబ్ద మయనఫల వృక్ష ఇతి అర్థః కరహాటకః అకారాంతః పుల్లింగ కరహాటక మూల శబ్దః అర్థ మయనఫల వృక్షః శమీ వృక్షం అతి పూజనీయ వృక్షం అస్తి ప్రాచీనకాలే అపి మైసూర్ మహారాజా దసరా విజయదశమి సమయే శమీ వృక్ష పూజనం కృత్వా తదనంతరం అంబారి ఉచ్యతే గజేంద్రస్ ఉపరి సింహాసనే స్థిత్వా మార్గే గచ్చతి ఇది శమీ వృక్ష రథసప్తమ్యాం దినే అపి సర్వే పూజనం కరోతి అల్పా శమీ శమీర స్యాత్ శమీసత్తు ఫలాశివా పిండీతకో మరువకః శ్వసనః కరహాటకః అల్పా శమీ శమీర స్యాత్ శమీసత్తు ఫలాశివా పిండీతకో మరువకః శ్వసనః కరహాటకః శల్యశ్చ మదనే శక్రపాదపః పారిభద్రకః భద్రదారు ద్రుకిలిమం శల్యశ్చ మదనే శక్రపాదపః పారిభద్రకః భద్రదారు ద్రుకిలిమం పీతదారు చ దారుచాన్ శల్యః అకారాంతః పుల్లింగ శల్య మూల శబ్ద మయనఫల వృక్షః
மதனஹ அகார அந்தப்புல்லிங்க மதன மூல சப்த மயனஃபல விருட்சஹ சக்ரபாதபஹ அகார அந்தப்புல்லிங்க சக்ரபாதப தேவதாரு விருட்சஹ பாரிபத்ரக அகார அந்தப்புல்லிங்க பாரிபத்ரக மூல சப்த தேவதாரு விருட்சஹ பத்ரதாருஹு உகார அந்த புல்லிங்க உகார அந்த நபம்சிகலிங்க பத்ததாரு மூல சப்த தேவதாரு விருட்சஹ இத்யர்த்தஹ துகிலிமம் அகார அந்த நபம்சகலிங்க துகிலிமா இது மூல சப்த அர்த்தஹ தேவதாரு விருட்சஹ பீததாரு உகார அந்த நபம்சகலிங்க பீததாரு மூல சப்த அர்த்தஹ தேவதாரு விருட்சஹ தாரு தாரு உகார அந்த நபும்சகலிங்க தாரு மூல சப்த தேவதாரு விருட்சஹ தேவதாரு விருட்சஹ மாலய பர்வதஸ்ய பரிசரே வர்த்ததே எதத் விருட்சஹ தெய்வ விருட்சஹ இதி அபி உச்யதே தெய்வ தாரு எதஸ்மாத் தெய்வ தாரு விருட்சஹ இதி அர்த்தம். சல்யஸ் சமதனே சக்ரபாதப பாரிபத்ரகஹ பத்ரதாரு த்ருகிலிமம் பீததாரு சதாருசாம். சல்யஸ் சமதனே சக்ரபாதப பாரிபத்ரகஹ பத்ரதாரு த்ருகிலிமம் பீததாரு சதாருசாம். பூதி காஷ்டம் அகாராந்த நபும்சகலிங்க பூதி காஷ்ட மூல சப்த அர்த்த தேவதாரு விருட்ச தேவதாருஹு உகாராந்த புல்லிங்க உகாராந்த நபும்சகலிங்க தேவதாரு மூல சப்த தேவதாரு விருட்ச பாடலிஹி இகாரந்த புல்லிங்க இகாரந்த ஸ்ரீலிங்க பாடலி இது மூல சப்த பாடலா அர்த்த பாடலா ஆகாரந்த ஸ்ரீலிங்க பாடலா மூல சப்த அர்த்த பாடலா அமோகா அகார ஆகாரந்த ஸ்ரீலிங்க அமோகா மூல சப்த பாடலா காசஸ்தாலி இகாரந்த ஸ்ரீலிங்க காசஸ்தாலி பாட்டலா இத்தியர்த்தம் பலேருஹா ஆகாராந்த ஸ்ரீலிங்க பலேருஹா மூல சப்த பாட்டலா பாட்டலா இத்தியே பாட்டலி வர்ணா ரோஸ் ட்ரம்பெட் ஃப்ளவர் இத்தியாதி பாட்டலா வர்ண வர்ணம் பிங்க் வர்ணம் அஸ்தி தஸ்மாத் பாட்டலா இது தஸ் புஷ்பஸ்ய நாம சஸ்யஸ்ய நாம அபி பாட்டலா. பூதிகாஷ்டஞ்ச சப்தஸ்யுஹ தேவதாருண்யபத்வயோஹ பாட்டலிஹ காட்டலாமோகான் காசஸ்தாலி ஃபலேருஹான். பூதிகாஷ்டஞ்ச சப்தஸ்யுஹ தேவதாருண்யபத்வயோஹ பாட்டலிஹ காட்டலாமோகான் காசஸ்தாலி ஃபலேருஹான். இதானிம் சர்வான் ஸ்லோகானி புனரேகவாரம் ஸ்ருணுமஹ.
इच्छा तुषारमलिवेष्टे रोचनः कूटशाल्मलिः चिरबिल्वो नर्तमालः करजश्च करञ्जके प्रतीर्यः पूतिकरजः पूतिकः कलिमारकः करञ्जभेदाष्टग्रन्थः मर्कट्यङ्गारवल्लरी रोही रोहितकः प्लीह शत्रुर्दाडिमपुष्पकः गायत्री बालतनयः खदिरो दन्तधावनः हरिमेदो विखदिरे कदरः खदिरे स्थिते सोमवल्कोऽप्यसव्याघ्र पुच्छगन्धर्वहस्तकौ एरण्ड उरुगुङ्कश्च रुचकश्चित्रकश्च सः चञ्चुः पञ्चाङ्गुलो मण्डवर्धमानव्यडम्बकाः अल्पा शमी शमीर स्यात् शमीसत्तु फला शिवा पिण्डीतको मरुवकः श्वसनः करहाटकः शल्यश्च मदने शक्रपादपः पारिभद्रकः भद्रदारुद्रुकिलिमम् पीतदारुच दारुच कूटिकाष्ठञ्च सप्त स्युः देवदारुण्यथ द्वयोः पाटलिः काटलामोघान् काचस्थाली फले रुहान् इदानीम् अग्रे पश्यामः स्वस्तिमन्त्रम् पठामि ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः सर्वेभ्यः धन्यवादः धन्यवादः महोदय धन्यवादः महोदय धन्यवादः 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 धन्यवादः